ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमि यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमि यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमि यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमि यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमि यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमि यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमि यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमि यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमि यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमि यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमि यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमि यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमि यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमि यस्य यस्य मम मुखं
पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमि यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमि यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमि यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमि यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमि यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमि यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमि यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमि यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमि यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमि यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमि यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमि यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमि यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय
यस्य यस्य दृश्यो भावमी यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमी यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमी यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमी यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमी यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमी यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमी यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमी यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमी यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमी यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमी यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमी यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमी यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमी यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा।
ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमि यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमि यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमि यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमि यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमि यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमि यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमि यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमि यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमि यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमि यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमि यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमि यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमि यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमि यस्य यस्य मम मुखं
पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमि यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमि यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमि यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमि यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमि यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमि यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमि यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमि यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमि यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमि यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमि यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमि यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमि यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय
यस्य यस्य दृश्यो भावमी यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमी यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमी यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमी यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमी यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमी यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमी यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमी यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमी यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमी यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमी यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमी यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमी यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमी यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा।
ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमी यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा। ॐ नमो भगवते कामदेवाय यस्य यस्य दृश्यो भावमी यस्य यस्य मम मुखं पश्याति तं तं मोहयतु स्वाहा।